नमो नमः। अद्य अस्माभिः सह वार्तालापाय संस्कृतक्षेत्रे विहितभूरिपरिश्रमाः नानाशास्त्रविशारदाः श्रीमन्तः डॉक्टर वेम्पटी कुटुम्बशास्त्रीमहोदयाः सम्प्राप्ताः सन्ति इति धन्याः खलु वयम्। विगतशताब्दस्य 50तमे संवत्सरे आन्ध्रप्रान्ते कृष्णामण्डलस्य समीपे एकस्मिन् ग्रामे लब्धजन्मानः श्रीशास्त्रीवर्याः यथा पारम्परिकशास्त्रेषु प्रवीणाः तथा आधुनिकेष्वपि आङ्ग्लसाहित्यादिषु अपि विषयेषु पारङ्गताः, साहित्यवेदान्तयोः विशेषाभिरुचिं दधानाः शास्त्रिणः काव्यरचनायामपि नितान्तनिपुणाः। पाण्डिचेरीस्थिते विश्वविद्यालये प्राध्यापकत्वेन विभागाध्यक्षत्वेन च तदनु राष्ट्रीयसंस्कृतसंस्थाने अपि आदौ निदेशकत्वेन पश्चात् कुलपतित्वेनापि बहु कार्यं कुर्वद्भिः श्रीशास्त्रीभिः यथा महती छात्रमण्डली विस्तारिता तथा संस्कृतप्रचाराय अपि महान् योगः प्रदत्तः। इंटरनेशनल एसोसिएशन ऑफ संस्कृत स्टडीज इत्यस्य अध्यक्षत्वेन देशात् बहिरपि विदेशेषु कार्यं कृत्वा वसुधैव कुटुम्बकम् इत्युक्तिं समर्थितवन्तः कुटुम्बशास्त्रिणः। भारतस्य राष्ट्रपतिमहोदयेन प्रदत्तेन संस्कृतपण्डितसन्मानेन सहैव शृङ्गेरी काञ्ची पेजावरपीठेभ्यः शास्त्रिभ्यः प्रदत्ताः नैके सन्मानाः तेषाम् असाधारणं विद्वत्त्वम् अविरतं परिश्रमं विशुद्धं चरितं च प्रमाणयन्ति। शास्त्रिणः नमो नमः। नमो नमः। आकाशवाणी केन्द्रे वार्तालापे मनसा वाचा च भवतः स्वागतं व्याहरामि। धन्योऽस्मि। आरम्भे तावत् श्रोतुमिच्छामः भवतां संस्कृतक्षेत्रे प्रवेशः कथं जातः, के च भवतां गुरवः, के भवन्तं प्रेरितवन्तः इत्यपि। साधु। बाल्ये एव अष्टमे वयसि उपनीतोऽहं। ततः पूर्वमपि अधिकसामान्यविद्याप्रणालीमपि नान्वभूवम्। सपदि पितृचरणाः वेदाध्ययनार्थं तिरुमलतिरुपतिदेवस्थानेन सञ्चाल्यमानायां श्रीवेङ्कटेश्वरवेदपाठशालायां मां प्रवेशितवन्तः। 5 वर्षाणि प्रायः तत्र ऋग्वेदस्य संहितान्तपर्यन्तम् अध्ययनमकरवं, वेदाध्ययनम्। एवं तत्र मम गुरवः ब्रह्मश्री आर् वेङ्कटरमणाचार्य महाभागाः। तदनु किञ्चित् संस्कृते प्रेमाधिक्यात् अपि च उत्साहाधिक्यात् स्वग्रामं मचिलीपट्टणमेव गत्वा ततः नातिदूरे ग्रामे चिट्टिगूडूरु नाम्नि ग्रामे श्रीनारसिंहसंस्कृतकलाशाला इति पारम्परिकरीत्या संस्कृताध्ययनार्थं प्रतिष्ठापिता काचित् महाकलाशाला आसीत्, महाविद्यालयः। तत्र संस्कृतसाहित्यविद्याप्रवीणा इति आन्ध्रा यूनिवर्सिटी द्वारा चाल्यमाना पाठ्यक्रमे प्रविश्य 5 वर्षाणि यावत् साहित्यविद्याप्रवीणा इति बिरुदं प्राप्त, टैटल्, ओरियेण्टल् टैटल् इति कथयन्तः आसन्। आन्ध्रविश्वविद्यालयेन दीयमानम् आसीत्। तदनु परमपूज्यानां प्रातस्मरणीयानां साक्षात् शिवावतारभूतानां श्री चन्द्रशेखरेन्द्र सरस्वती श्रीपादानां काञ्ची पीठाधिपतीनाम् आज्ञानुसारम् अहम् उद्योगादिषु प्रवृत्तिं रुद्ध्वा पुनः अध्ययने प्रवृत्तः, वेदान्ताध्ययने प्रवृत्तः मद्रपुरी संस्कृतकलाशालायां। तत्र तेषाम् आज्ञा मूलकारणमासीत्। सा आज्ञा परिपालिता। आज्ञापि किञ्चित् दूरं नूनं परिपालिता, न तु पूर्णतः इति वक्तुं न शक्नोमि। तत्र वेदान्तशिरोमणि इति परीक्षायां कोर्स् प्रणालिकायां प्रविष्टः ब्रह्मश्रीयुतानाम् अत्यन्तपण्डितप्रवराणां ब्रह्मश्री एस्.आर्. कृष्णमूर्ति शास्त्री महाभागानां तथा पण्डितराजे इत्यादि बिरुदभूषितानां वेपत्तूरु सुब्रह्मण्यशास्त्री महाभागानां च अन्तेवासित्वम् अनुभूय 4 वर्षाणि यावत् वेदान्तशिरोमणि इति मद्रास् विश्वविद्यालयेन
दीयमानम् ओरियण्टल् टैटल् परीक्षायां कृतार्थः अभवम्। एवं तदनु तत्र राष्ट्रीयसंस्कृतसंस्थानेन दीयमान विद्यार्थिवेतनवृत्तिं प्राप्य कुप्पुस्वामिशास्त्री रिसर्च् इन्स्टिट्यूट् इति संस्थायाम् अत्यन्तविश्वप्रसिद्धानां गुरुचरणानां डाक्टर् वी राघवन् महाभागानां मार्गदर्शने धर्मसूरेः साहित्यरत्नाकरस्य पाठसमीक्षात्मकं सम्पादनम् अध्ययनं च इति विषयमाश्रित्य शोधकर्मणि प्रवृत्तः विद्यावारिधि इति उपाधिं संस्थानत एव प्राप्तवान् आसम्। परन्तु बाल्यतः मम मनसि या इच्छा आङ्ग्लादि सामान्यपठनप्रणाली मम नासीत् जीवने इति तत्रापि अपूर्तिम् असहमानः किञ्चित् स्वप्रयत्नमात्रेण मेट्रिकुलेशन् इति परीक्षा आन्ध्रा यूनिवर्सिटीतः प्री यूनिवर्सिटी कोर्स् इति परीक्षां मद्रास् यूनिवर्सिटीतः उत्तीर्य अनन्तरं श्रीवेङ्कटेश्वर विश्वविद्यालयतः इंग्लिश लिटरेचर फिलासफी इत्यादि हिस्टरी इति अंशत्रयं स्वीकृत्य आधुनिकाः विषयाः अपि साधिताः। अनन्तरं MA फिलासफी अपि कृतम्। एवं रूपेण उभयथा अध्ययने के लाभाः? लाभास्तु नूनं सन्ति, यतः खड्गस्य धाराद्वयमपि यथा उपकारकं भवति तद्वत् जीवनस्य बहु उपकारः अनेन अभवत्। यतोहि संस्कृतगतान् शास्त्रीयविषयान् बहुदूरं यावत् अहम् अन्य आङ्ग्लादिभाषासु अपि प्रकटयितुं शक्तः आसम्। क्रमेण तत्रापि शक्तिं वर्धितवान् आसम्। प्रज्ञा विवेकं लभते भिन्नैरागमदर्शनैः अपि च तादृशविषयाध्ययनेनापि बुद्धिः अतीव सूक्ष्मा अतीव प्रवृद्धा भवति। ज्ञानं तु सर्वम् उपकारकमेव। अध्ययनेन सहैव अध्यापनमपि संशोधनमपि भवद्भिः बहुकालं यावत् विहितमस्ति। तत्र विशेषतः पाण्डिचेरी मध्ये तथा च नवदिल्ल्यां राष्ट्रीयसंस्कृतसंस्थानमध्ये अपि भवद्भिः महती सेवा विहिता अस्ति। तां सेवाम् अधिकृत्य श्रोतुमिच्छामः। के च तत्र उपायाः भवद्भिः विहिताः, कथं च ते सुफलात् जाताः? पाण्डिचेरी विश्वविद्यालये अहं तिरुपतौ राष्ट्रीयसंस्कृतसंस्थानमिति अद्यत्वे कथ्यमाने पूर्वं केन्द्रीयसंस्कृतविद्यापीठमिति कथ्यमाने महाविद्यालये अहम् अध्यापकरूपेण प्रायः 12 वर्षाणि कार्यमकरवम्। तदनु प्रायः अकस्मादेव पाण्डिचेरी सेण्ट्रल् यूनिवर्सिटी मध्ये मम प्रोफेसर् तथा विभागाध्यक्ष इति पदे नियुक्तिरासीत् 90तमे वर्षे। तत्र मम नियुक्तिः आसीत्, चयनमासीत्, चयनानन्तरं नियुक्तिरासीत्। तत्र प्रवृत्तः सामान्यप्रक्रियायां संस्कृतविषये धाराद्वयं वर्तते। पारम्परिक अध्ययनधारा एका, अपि च किञ्चित् अधुनातन अध्ययनधारा एका इति। तेन मम तत्र गमनस्य तात्पर्यमपि इदमेव आसीत्, तत् अन्यधारायामपि किञ्चित् अनुभवं प्राप्नुयामिति। स च महान् अनुभवस्तत्र मया प्राप्तः। 10 वर्षाणि सेवामकरवम्। तदनु राष्ट्रीयसंस्कृतसंस्थाने प्रथमं निदेशकत्वेन, यस्मात् तस्मिन् समये संस्थानं डीम्ड यूनिवर्सिटी इति सम्मानित विश्वविद्यालयरूपेण स्वीकृतं नासीत्। अतः निदेशकपदे गत्वा पुनः तत्र अस्मदादीनां प्रयत्नैः भगवतः कृपया परिस्थितीनाम् आनुकूल्येन सर्वतोमुख आनुकूल्यमासीत्। अतः तेन कारणेन विश्वविद्यालयो यदा जातः तदानीं केन्द्रसर्वकारः मामेव पुनः तत्र चयनमासीत्। पुनः द्वितीयवारं चयनमपि आसीत्। प्रक्रिया तु समाना। ते मामेव चित्वा पुनः कुलपतिपदे नियुक्तवन्तः। भवन्तः प्रथमे कुलपतयः अस्य संस्थानस्य? एवं मम निदेशकत्वसमये एव विश्वविद्यालयत्वप्राप्तिरपि आसीत्। तर्हि प्रथमतया एव कार्यं तत्र करणीयम् आसीत्। किं काठिन्यं तथा च के च प्रयासाः तत्र विहिताः? तत्र बहु काठिन्यमस्ति इति नाहं विभावयामि। यतोहि संस्थानं तु 30 वर्षेभ्यः वर्तते स्म। अतः डीम्ड यूनिवर्सिटी स्टेटस् इति केवलं तस्य प्रामाणिकता कृते कतिचन
क्लेशानाम् अपनोदनाय अपेक्षिता आसीत्। अपेक्षितमासीत्। परन्तु तेन कार्ये बहुवैषम्यं किमपि नास्ति, यद्यदस्ति तत् सामान्यं कथमपि निर्व्यूढवान्। तदात्वेव संस्कृतस्य प्रसाराय पाठ्यक्रमाणां निर्माणम् अभवत् इति। एवं पाठ्यक्रमाः तत्र मम उपक्रमरूपेण किञ्चित् मम बहवः संस्कृतबान्धवाः सहायकाः आसन्, एकाकिना किमपि न कृतं। किन्तु अनौपचारिकसंस्कृतशिक्षणमिति एकः प्रकल्पः मया स्वीकृतः, यतोहि सामान्यजनानामपि संस्कृतविषये अध्ययनं भवितुमर्हति इति। अनन्तरं संस्कृतभारतीसदृशसंस्थाः स्वप्रयत्नेन कुर्वाणाः सन्ति, परन्तु मम चिन्तनं किमासीत्, अध्यापकं विना, एवं अत्र तु संस्कृतभारतीकार्यक्रमेषु कोऽपि अध्यापकः शिक्षको भवति, शिक्षकं विना एव, अपि च भाषान्तरप्रयोगं विना पुस्तकद्वारा एव संस्कृताध्ययनं प्रथमक्षणतः संस्कृतमाध्यमेन भवेत्। साक्षात् पद्धत्यां, परन्तु पुस्तकमेव अस्ति, न तु शिक्षकः। कति छात्राः लाभं गृहीतवन्तः? लक्षशः। प्रायः इदानीं तु सा संख्या कुत्रापि भवति। मम कार्यकाले एव 10,00,000 तत्र जाताः। अपि च सर्वेषां तेषाम् एकं डेटा बैंक अपि अस्माभिः कृतं। तत्र कीदृशाः कति कुत्र सञ्चालितं सर्वं सम्यग् रूपेण पत्रव्यवहारोऽपि सम्यग् रूपेण कृतः इदानीमपि द्रष्टुं शक्नुमः। तत्रैव तदुपकारकतया एकपुस्तकमुद्रणमपि अस्माभिः सम्भूय प्रकाशितं, यत्र अहं सम्पादकः। तत् संस्कृतस्वाध्यायः इति 5स्तरीयपाठ्यक्रमः चिन्तितः। तत्र 4th स्तरपर्यन्तम् अहमेव तत्र कुलपतिरूपेण स्थित्वा मार्गदर्शनमकरवम्। अनन्तरं ये आगतास्ते कुर्वाणाः सन्ति। तस्य निर्माणे प्रायः वर्षत्रयं व्ययितम्। अत्यन्त तस्य प्रसिद्धिः अपि च प्रशस्तिः एवं जाता। तेन कारणेन मम अतीव व्यक्तिगत अभिज्ञानं बहु उत्तमम् अभवत्। देशे विदेशेषु सर्वत्र मन्ये इदानीं यत्र कुत्र प्रायः 1,03,000 पुस्तकानि विक्रीतानि। तर्हि अनौपचारिकरूपेण संस्कृतस्य अध्यापनम् आवश्यकम् इति भवन्तः मन्यन्ते? अवश्यं चिन्तयामि, यतोहि औपचारिकसंस्कृताध्ययने कतिचन क्लेशाः सन्ति। यान् क्लेशान् वयं प्रायः जानीमः। इदानीं पुनरावर्तनस्य अपेक्षा, तत्र सीमा अपि अस्ति। अपि च एकः अन्यः क्लेशो वर्तते, त्रिभाषासूत्रमिति अस्माकं भारतस्य नीतिरस्ति। एतेन कारणेन अहिन्दी राष्ट्राणि यानि सन्ति तत्र संस्कृतस्य महान् ह्रासः स्वाभाविक एव आसीत्। कारणं मातृभाषा तु प्रथमस्थाने भवति, हिन्दी अपरिहार्या भवति, आङ्ग्लमपि बहुदूरं यावत् अपरिहार्यं वर्तते इति कृत्वा भाषात्रयं यदा सम्पन्नं संस्कृतस्य स्थानं न्यूनम् अभवत्। अहिन्दीराष्ट्रकथा, हिन्दीराष्ट्रे तु भवितुमर्हति संस्कृतं, परन्तु येन केन प्रकारेण यद्यपि भाषात्रयं त्रिभाषा पालिसी इति कथयन्ति, 3 लैंग्वेज पालिसी इति कथयन्ति, परन्तु वस्तुतः पश्यामश्चेत् जागरूकतया भूमौ अद्य पश्यामश्चेत् भाषाद्वयमेव अधीयमानं प्रायः सर्वत्र वर्तते। अहम् अधिकमत्र विस्तरेण वक्तुं न शक्नोमि। तदपि एकं कारणम् अभवत् संस्कृतस्य किञ्चित् हासार्थम्। अतः कथमपि संस्कृतं जनेषु नेतव्यम् इति अहं संस्कृतभारत्याः कार्यकर्ता प्रथमदिनादारभ्य अद्य पर्यन्तम्। अतः तया भारत्या प्रेरणां प्राप्य अहं किञ्चित् इन्स्टिट्यूशनलैस् कर्तुं प्रयत्नम् अकरवं मम कार्यकाले। प्रयत्नस्तु भवद्भिः विहिता एव, सप्रयत्नः सुफला एव इति मन्यामहे। एवं रूपेण अध्ययने, अध्यापने तथा च संस्कृतप्रसारणे अपि, प्रचारकर्मणि अपि भवन्तः बहुकालं यावत् व्यग्राः। परं स्वीयमपि संशोधनं, स्वीयं लेखनं न परित्यक्तं भवद्भिः। विशेषतः काव्यरचनायां भवतां योगः महान् इति शृण्मः। तर्हि काः कविताः सन्ति? काव्यरचनायां योगदानं सुमहदिति वक्तुं नाहं शक्नोमि। बहु कृतं मया, परन्तु कृतस्यापि लघुप्रयत्नस्य अभिज्ञानं सुमहज्जातमिति तु सत्यं। यतोहि तत्र किमपि गुणातिशयं विद्वांसः कवयः सहृदयाः अनुभवन्ति। गवेषणादिष्वपि धर्मसूरि मम
शोधप्रबन्धः राघवन् महोदयेरेव अतीव प्रसन्ना भूत्वैव अनुभूतवन्तः। अतः तस्य मुद्रापणमपि अकरवम्। अपि च बहुविधशोधलेखाः मम सन्ति। बहुविधसेमिनार्स् कान्फरेन्सस् मध्ये यत्र यत्र गमनं दार्शनिकरूपेण एका मुद्रा तादृशप्रकाशनैः मया प्राप्ता। कविता तु कदापि मम मुख्यस्रोतसि नास्ति। परं तेलुगुभाषायां याश्च प्रख्याताः कविताः सन्ति ताः अनुद्य भवद्भिः संस्कृते एवं अयमेव मम प्रयासः। यतोहि संस्कृते यदि कविता भवति चिरस्थायिनी सा भवितुम्, अपि च सर्वत्र प्रसारस्तस्य भवितुमर्हति इति कृत्वा तेलुगुभाषायां मदभिमतकवयः केचन आसन् बाल्यतः। अतः तेषां कविताः कथमपि संस्कृते अनूदितुं यथोचितं प्रयत्नम् अकरवम्। तासु कवितासु अन्यतमां श्रोतुमिच्छामः। महान् सन्तोषः। अत्र गान्धीमहात्मनः इदानीं सार्धशतजयन्ती प्रवर्तते इति कारणात् एका लघ्वी कविता, एषापि अनुवादरूपैव कृपया श्रावयन्तु। मूलकविता तु करुणश्री जन्ध्याल पापయ్య शास्त्री महोदयानां तेलुगु मध्ये वर्तते। ते अनुवादः अस्ति पद्मश्री बिरुदभाजः। अहं संस्कृते अनुवादम् इदानीं श्रावयामि। कृपया। अलं निवेशः पदयोः करोति राजन्यमार्तिक्य विधिं किरीटैः। अलं प्रयाणं च समेति पल्लीग्रामश्च घोषैर्जयशब्दपूर्णैः। अलं प्रसारः पटकस्य हस्ताः कुर्वन्ति कार्तस्वरवृष्टिमेव। व्यादानमात्रं हि मुखस्य चालं तिष्ठन्ति कोट्यः शिरसां नियोगे। अलं स्मितं चैव मनांसि यान्ति देदीप्यतां दीपद्दिनजनस्य सद्यः। अलं हठो वै पुरतो नमन्ति सम्राट् शिरांसिह च तातगन्धे। अत्र अलमित्यव्ययस्य योगः प्रत्येकं श्लोके वर्तते। वर्तते पर्याप्त्यर्थे मया प्रयुक्तः। तत्र किं वृत्तम्? उपजातिरेव। उपजातिवृत्तिरेव गाने अहम् इतस्ततः अकरम्। उपजातिवृत्ति सुष्ठु। एवं रूपेण अनुवादो नाम कठिनकर्म एव। तत्रापि काव्यस्य अनुवादः कठिनतरः एव। सोऽपि भवद्भिः विहितोऽस्ति। काव्येन सहैव नाटके अपि भवतां रुचिः वर्तते एव। नाटकानां दिग्दर्शनमपि भवद्भिः विहितमिति श्रूयते। तद्विषये यदि किञ्चित्। एवमेव बाल्ये तु स्वयम् अभिनीतवान्। बहुविधपुरस्कारान् अपि प्राप्तवान् आसम् अभिनयकला कारणात्। तिरुपतौ यदा आसं तदानीं तत्तत् प्रसङ्गे छात्राणां द्वारा संस्कृतनाटकानां मञ्चीकरणं मम दायित्वे आसीत्। अहं किञ्चित् तत्र प्रगल्भः इति कृत्वा प्रायः 10-12 नाटकानि तदा मया प्रस्तावितानि मञ्चीकृतानि। तेष्वेव दिवसेषु नाटकद्वयम् आल् इण्डिया रेडियो आकाशवाणी द्वारा अपि विजयवाड केन्द्रतः प्रकाशितमभवत्। अपि च तत् बहुवारं तैः आवर्तितमासीत्। यतोहि पब्लिक् नाम जनानाम् आदरः वर्तते इति कृत्वा 2-3 ते प्रसारितवन्तः इति ते माम् असूचयन्। अनन्तरं दिल्ली गमनानन्तरं यस्मात् कश्चन संस्कारो वर्तते। अपि च अहं साहित्यिकः। साहित्ये तु नाटकं तु रुचिकरं भवत्येव इति कृत्वा दिल्ली गमनानन्तरं कौमुदी महोत्सवः इति मया कश्चन उपक्रमः तत्र साधितः। अस्माकं छात्रैरेव न तु अन्यैर्जनैः यथाशक्ति एकत्र दिनत्रयव्यापि कार्यक्रमे 10 परिसराः आसन्। अतः 10 नाटकानि तैः प्रस्तुतीकरणीयानि। तत्र प्रथम द्वितीय तृतीय प्रत्येकमपि समूहतः अपि इति व्यवस्था काचित् कृता।
तस्मिन् क्रमे 50 संस्कृतनाटकानि मम कार्यकाले मया संस्थाने कार्यकाले मया मञ्चीकृतानि। काव्यशास्त्र तत्र बहु आदरः, बहूनां विशेष अतिथीनाम् आमन्त्रणं क्रियमाणमासीत्। सर्वे बहु सन्तुष्टाः आसन्। सुष्ठु संस्कृतप्रचाराय भवन्तः बद्धपरिकराः एव। परम् आधुनिके काले संस्कृतस्य का स्थितिः वर्तते, तथा च संस्कृतस्य उज्जीवनं कथं कर्तव्यं, कस्माच्च कर्तव्यं? जगति प्राचीनतमासु भाषासु एषा अन्यतमा वर्तते। तस्य उज्जीवनस्य का आवश्यकता अस्ति? कथञ्च तत् साधनीयं? महान् असौ प्रश्नः। यथा अहं प्रसङ्गवशात् पूर्वमपि किञ्चित् निवेदितवान् यत् त्रिभाषासूत्रकारणात् क्वचित् संस्कृतस्य औपचारिकाध्ययने ह्रासः अभवत्। अनन्तरम् अद्यत्वे सर्वत्र विज्ञानं तथा तन्त्रविद्या इति तत्र छात्राः श्रद्दधते, न तु संस्कृते महती। यद्यपि सर्वे संस्कृतप्रेमिणः, सर्वे संस्कृत अनुरागवन्तः। इदानीं स्थितिः कथं वर्तते इत्युक्ते अनुरागवती सन्ध्या दिवसस्तत्पुरस्सरः अहो दैवगतिश्चित्रा तथापि न समागमः इति सूक्तिवत् जनेषु अनुरागो वर्तते, परन्तु संस्कृतस्य वृद्धिः न भवति, किञ्चित् ह्रियमाणा एव अस्ति इति चिन्तयामः। तत्र किञ्चित् करणीयं। संस्कृतं नास्ति चेत् भारतस्य एकमात्र वैशिष्ट्यं संस्कृतमिति अहं सर्वदा कथयामि। संस्कृतातिरिक्तं संस्कृतवाङ्मये विद्यमानवस्त्वतिरिक्तं सर्वं वस्तु भारतात् बहिरपि सर्वत्र वर्तते। अतः भारतं स्वविशिष्टतया स्वेमहिम्नि प्रतिष्ठितं यदि भवितुमर्हति तर्हि संस्कृतस्य उत्थानं, संस्कृतं न विस्मरणीयं भारतेन। तथापि कालानुरोधतया किमपि करणीयम्। अतः अहं मन्ये औपचारिकया रीत्या यथाशक्ति शासनादिकम् अनुकूलतया कार्याणि कुर्वदस्ति। तेन सह अस्माकं संस्कृतबन्धूनां स्कन्धयोः दायित्वं वर्तते यत् सामान्यप्रजासु अपि च उदरपोषणार्थं जीविका कृते यत्किञ्चित् पठतु नाम, परन्तु संस्कृतस्य रक्षार्थं, संस्कृतस्य प्रतिष्ठार्थं संस्कृतमपि अध्येतुं शक्नोति। बाल्यतः शालायाम् अध्येतुं न शक्नोति चेत् वयस्को भूत्वापि अध्येतुं शक्नोति। यथा कथमपि संस्कृतशास्त्राणां, संस्कृतवाङ्मयस्य, संस्कृतशास्त्राणां, दर्शनानां च वेदादीनामपि पाठो भवेत् इति। अतः उभयथा क्रियमाणः प्रयत्नः कालान्तरे किञ्चित् संस्कृतस्य स्थितिं वर्धयेदिति, सफला भवेदिति इच्छामि, भगवन्तं च प्रार्थये। परन्तु क्वचित् विदेशेषु विद्यमानबन्धुषु मया अनुभूतं तत्। बहुवारं तत्र गत्वा संस्कृताध्यापनम् अकरवम्। ते सर्वे स्वजीवने IT इत्येतदाश्रित्य स्वस्वजीवनं यापयन्तः बहु अत्यधिकसेवां संस्कृतस्य कृते कुर्वाणाः सन्ति। किमस्ति उदाहरणं? व्युत्पन्नाः प्रगल्भाः अपि जायमानाः सन्ति। तत्र संस्कृतभारती तत्र प्रमुखपात्रं वहति। तत्रैव अहं तेषां पक्षतः अध्यापनार्थं यदा गतः, कदाचित् अध्यापनसमये मम तु क्लेशे एव आसीत्। तत्र ते छात्रारूपेण ये वर्तन्ते बुद्धिमन्तः, ते तु बुद्धिमन्तः स्वभावतः इति कृत्वा समासविग्रहादिकथने कदाचित् मम मार्गदर्शनमेव मध्ये मध्ये कुर्वन्तः ते आसन्। यदा अहं विचिकित्समानः कदाचित् कथं वदामि इति चिन्तयन् आसं, तदानीं ते स्वयं कथयन्ति स्म। तावद्दूरं ते वर्धन्ते। अपि च एकसप्ताहे अस्माभिः प्रस्तुतं वस्तु सर्वात्मना ध्वनिमुद्रणं कृत्वा तदेव आश्रित्य पुनः अस्माकं गमनपर्यन्तं साङ्गोपाङ्गं तस्य पुनरध्ययनं कृत्वा तदर्थमपेक्षितकोशव्याकरणादीनामपि अधिकाध्ययनं कृत्वा अन्यपर्याये यदा वयं गच्छामः तेषां स्तरः तदूर्ध्वं वर्तते, उन्नतः वर्तते इति कृत्वा अहं रामायणम् आरभ्य सरलतमं रघुवंशं, कुमारसम्भवं, मेघ, इदानीं किरातार्जुनीमपि अध्याप्य आगतवान्। तावद्दूरं किरातार्जुनीमपि ते अवगतवन्तः। एवं रूपेण संस्कृतं नाम भारतस्य विशेषः अस्ति। परं
किम् एषा भाषा विश्वभाषा भवितुम् अर्हति? अन्येषु देशेषु भवद्भिः यात्रा नैकः विहितः, तत्र का स्थितिः वर्तते? किम् एषा विश्वभाषा? वस्तुतः संस्कृतं तु विश्वभाषा इदानीमेव वर्तते। एवं यतोहि अहम् अन्ताराष्ट्रीयसंस्कृताध्ययनसमवायस्यापि अध्यक्षः आसम्। वर्ल्ड् विश्वसंस्कृतसम्मेलनेषु न्यूनाधिकभावेन 60तः उपरि 70 देशेभ्यः जनाः तत्र संस्कृतविद्वांसः आगत्य पत्राणि प्रस्तुवानाः आसन्। इत्युक्ते सार्धैकशत देशेषु अर्धाधिकदेशेषु संस्कृतं वर्तते एव। तत्र संस्कृतस्य उपेक्षा नास्ति। नास्ति। एतावत् दूरं व्याप्तिः कस्याः अन्यस्याः भाषायाः नास्ति एव। अतः विश्वभाषा अस्ति। प्रथमं संस्कृतं वयं किं कामयामहे? संस्कृतं प्रथमं भारतस्य भाषा भवतु। अपि च भारतस्य संस्कृतस्य कृते कापि प्रतिष्ठा शासनेन सम्पादनीया। अन्ततो गत्वा हिंदी तु वर्तते राष्ट्रभाषारूपेण, राजभाषारूपेण, अन्य सांस्कृतिकभाषा रूपेण वा यया कयाचित् अस्याः प्रतिष्ठा वर्धनीया। विशिष्य शालीयस्तरे संस्कृताध्ययनस्य ये भवितुमर्हन्ति उपायाः, कदाचित् भाषाचतुष्टयमपि अध्येयं भवति। इदानीमपि कतिचन विदेशेषु भाषाचतुष्टयम् अध्यीयमानं वर्तते इति कृत्वा चतुष्टयमपि अध्येयं भवति। तथापि संस्कृतस्य स्थानं तु शालीय शैक्षणिकस्तरे यदि वयं सुदृढं कुर्मः तर्हि संस्कृतस्य प्रगतिः भवितुमर्हति। अपि च एवं भवेदेव। प्रथमं भारतं संस्कृतं भारतस्य भाषा भवतु, भारतस्य राजभाषा हिंदी, राष्ट्रभाषा भवतु संस्कृतम्। एवं शास्त्रिणः भवन्तः अत्र भवन्तः समयप्रदानेन अस्मान् अन्वगृह्णन् इति भवतः प्रति धन्यवादान् व्याहरामि। अन्ततश्च तत्र भवत्सु चिरस्य अनामयं पुरुषायुषं वृतं भरां प्रज्ञां च वितरतात् परमेशः इति अभ्यर्थये। धन्यवादः। अतीव अधमर्णोऽस्मि, अतीव कृतज्ञोऽस्मि आकाशवाणी कृते, विशिष्य च भवादृशानां विदुषां कृते। नमस्कारः, धन्यवादः, प्रणामः।